सहनाववतु सकनौ भुनक्तु सकवीर्यङ्करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगुं हरिं विश्वमेवेतपुरुषस्थ विश्वमुपजीवति पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरब्रह्मा तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः। यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्भविच्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाचकं हृदयाञ्चप्यतोमुखम् अधो निष्ठामिदस्यान्ते नाभ्यामुमृतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महद् सन्ततकं शिलाभस्तुलम्बत्याकोशसन्निभं तस्यान्ते शुश्रगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखा सोऽग्रभुग्गिवचन्निष्ठन्नाहारमजरकविः तुर्यगूर्धमतश्चायी रश्मियत्सच्चन्ददा सन्दापयति सन्देहमापातदलमस्तः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था दिग्दुल्लेखे वभासुरा नीवारशूकवत्वन्नी पीतापा सत्यणूपमा तस्या आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव हरिसेन्द्रसोक्षरपरमस्वराट् रतकं सत्यं परब्रह्मं पुरुषं कृष्णपिङ्गलं ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।